परमजी सक्तया 9 वर्ष द्विसहस्रं चतुर्विंशतिः सफलं भवतु इति वार्षिकं परम निवेदनम्। प्रवा 1 तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9। परम जी अस्मिन् परम निवेदने स्वस्य दिव्य शक्तिं ददातु। 2000 चतुर्विंशतिः मम कृते पृथिव्याः कृते च लाभप्रदं कृत्वा। परम जी भवतः सामर्थ्येन 2023 संपूर्णं वर्षं सुव्यवस्थितं। थैंक योर होलिनेस परम जी। बहु धन्यवादः। अस्मिन् वर्षे मम व्यवसायः कृषि पशुपालन नौकरी कार्ये अधिकं सफलतां ददातु। मया स्वदेशः समृद्धः कर्तव्यः। अधिकं धनम् आगतं खर्चसः न्यूनः भवतु। तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। अहं पृथिव्याः प्रचारे अपि व्ययिष्यामि। ऋणं मुक्तं कुरुत्। धनेन प्रगति कृत्वा अपि अहं परमजी सम्मुखे सर्वेषां पृथिव्याः कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पृथिव्याः कक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। यथाशक्ति अहं वर्षे पूर्णे आयवृद्धिवर्गाणाम् आतिथ्यं करिष्यामि। 2024 यत् प्रकरोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तमं पृथिव्याः अभियानकः भवितुम् इच्छामि तथा परमजीस्य प्राणिनः अन्वेष्टव्याः। मिशन पृथिव्याः कैलेंडर। प्रत्येक गृहे गृहे अंतर्गत अहम सप्ताहे 1 तः 10 घण्टापर्यन्तं मम क्षेत्रे प्रत्येक गृहे पृथिव्याः कैलेंडर तथा गुडलक पत्रकार्ड प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमे दिने च मम अभियान कार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। पृथिव्याः शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। पृथिव्याः इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः आज्ञाकारी वीरः पृथिव्याः कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। जनवरी मासे अस्मिन् शरदृतौ शरीरं मनः च स्वस्थं तिष्ठति। रोगप्रतिरोधकशक्तिः च वर्धते। शीत मलेरिया डेंग्यू आदि रोगेण पीडिताः न भवेयुः। अहम् अपि यथाशक्ति व्यायामं कुर्वन् एव भविष्यामि। यदि व्याधिः भवति अतः पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण पृथिव्याः कक्षायां भागं गृह्णात्। मनः च मम कृते पृथिव्याः कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं च 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। अहं जनहिताय पृथिव्याः सार्वजनिककार्यमपि करिष्यति। सर्वेक्षणकार्य पृथिव्याः शक्तिद्वारा लाभस्य विषये शोधं च अहं करिष्यामि। अहं शुक्रवासरे
परमजी ध्यानकक्षायां भागं गृह्णामि। 2024 वर्षे पृथ्वीवाई इत्यस्य तार्किकप्रचारार्थ विशेषबुद्धिः ददातु। जनान् वक्ष्यति तेषाम् ईश्वरं धर्मप्रति विश्वासं कुर्वन् भवः। परन्तु पृथ्वीवाई इत्यस्य शक्तीनां यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। व्याधितः मुक्तिं प्राप्स्यसि। आयस्य वृद्धिः च भविष्यति। ऑनलाइन पृथ्वीवाई कक्षायां भारते विदेशेषु च अन्येषु शाखाः चैनलेषु P3YTHF इत्यत्र भागं गृह्णात्। अहं सम्पूर्णदेशे विश्वे च विपत्तो वसन्तः जनानां कृते गुड्लक् पप्रकार्ड् प्रदास्यामि। पप्र परमयोगं च पाठयिष्यामि। अहं सर्वे समाजे जनान् सूचयिष्यामि यत् पृथ्वीवाई शक्ति इत्यस्य शक्तीनां बृहत्तमानि कार्याणि अपि कर्तुं शक्यन्ते। बृहत्तमाः समस्याः अपि राहतं प्राप्नुवन्ति। यदि व्यक्तिः तत् तर्करूपेण मन्यते तथा च यदि वयं डॉक्टर अजितस्य वचने विश्वासं कुर्मः, अहं जनान् पृथ्वीवाई इत्यस्य 3 महान् सिद्धान्तान् वदन् एव भविष्यामि। 1. सत्यं पृथ्वीवाई कार्य करोति। 2. पात्रता प्रामाणिकता आज्ञापालन वीरता। 3. जयघोष उपदेशं विना मोक्षः नास्ति। मम परिवारे वर्षे पूर्णे सुखं शान्तिः च आसीत्। मया अनावश्यकं क्रुद्धं न कर्तव्यं। बालकाः अग्रे गतवन्तः भद्रं भवतु। तेषां सम्यक् मार्गदर्शनं प्राप्तम्। उत्तमम् उपदेशं ददातु। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः आगच्छ। मम सद्बुद्धिः ददातु। बालकान् सुमूल्यानि ददातु। सत्यं शिक्षयतु। पृथ्वीवाई शिक्षयतु। कुशलछात्र परम निवेदन नित्यं पाठयिष्यामि। परम विद्यामन्त्रस्य प्रशिक्षणं च दास्यामि। गृहे धनवृद्धि हेतु परम लक्ष्मी मंत्रदीक्षा अपि गृह्णामि। पृथ्वीवाई गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टिः। हानिकारक संगति। ऊर्ध्ववायुः। दुष्टात्माः। आर्थिक समस्याः। दुर्घटना। अग्निः। भूकंपः। तूफानः। अतिशीतः। नकारात्मक विचारः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य सम्पूर्णवर्षे च रक्षणं कुर्वन्तु। गंभीर स्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथ्वीवाई शक्तिना सह पारं करिष्यामि। नूतनवर्षे जुलाई मासे परमजी संवत् 31 आरभ्यते। परमजी न्यूमार्गं PDME साहित्यमध्ये PDME स्थानानि भ्रमणं कर्तुम् आदेशः दत्तः। परमजी संवत् कर्कमास, परमजी भक्तिमास, प्रथम मास परमजी लिखितवान् अस्ति। उमरगामे परमजीनां PDME शक्ति, कुंभ शक्ति, इच्छापूर्ति शक्ति स्थापिताः अस्ति। अधिक पृथ्वीवाई शक्ति इच्छुक कट्टर पृथ्वीवाई कर्ता परमजी इत्यस्य आदेशानुसार उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्रा भक्तिमास वार्षिक पृथ्वीवाई कक्षा 2024 अगस्त 4 रविवासरे प्रातः 9 वादने। जनवरी मासे उमरगाम PDME यात्रा कक्षायां जनवरी 21 रविवासरे प्रातः 9 वादने समुद्रतट पितृशांति परमयोग। प्रातः 10 वादने PDME केंद्र कक्षा उमरगाम पृथ्वीवाई केंद्र आगंतु। मोबाइल
+918849969887 सूचयिष्यति। अहं पितृवाय पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। पितृवाय महोत्सव अस्मिन् वर्षे 4 बृहत् महोत्सव वर्ग मकर संक्रांति जनवरी 14, रामनवमी अप्रैल 17, गुरुपूर्णिमा जुलाई 21, दशहरा अक्टूबर 20 अहं धूमधामेन उत्सवं करिष्यति। यथासम्भव अहम् एतेषां चतुर्णां बृहत् वर्गाणाम् आतिथ्यं भविष्यामि। पितृवाय केन्द्र स्थापनादिन अल्थाण रोड 11 वर्षं परमजी जुलूस विद्यार्थी कक्षा जनवरी 7, गीता जयंती कक्षा समापन जनवरी 8, मासिक शिवरात्रि जनवरी 9, अमावस जनवरी 11। मकर संक्रांति पितृवाय महोत्सव जनवरी 14 रविवासरे अपराह्ये 1:30 निमेषेभ्यः परं दिवालीबाग SMC कम्युनिटी हॉल सूरत। मयूर पंचाल परिवारेण UK देशे 400तः अधिकाः अंग्रेजी पितृवाय कैलेंडर प्रचारिताः। यूयं सर्वे पितृवाय कार्यकर्तारः अतीव परिश्रम कुर्वन्तः। हिंदी अंग्रेजी कैलेंडर समाप्त। दिसंबर मासे उत्तर प्रदेशे प्रभुकर शर्मा परिवार, नंदिनी चक्रवर्ती आदि, कोलकाता वनिता दास, वर्षा नायक आदि, गोवायां पितृवाय प्रचारः सुव्यवस्थित यात्राम् आयोजनं कृतवान्। राजुभाई, अमीक्षा माता, डॉक्टर अजित इत्यादयः सुप्रचारं कृतवन्तः। बहुषु स्थानेषु पितृवाय कक्षायाः आयोजनं कृतम्। नूतनवर्षे अहं स्वक्षेत्रे 2-5 दिवसपर्यन्तं पितृवाय प्रचारयात्रायाम् अपि आयोजनं करिष्यामि। उमरगामे अपि वसिष्यामि। 2024 नियति परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। एतदर्थम् अहं वार्षिकं परं निवेदनं बहुधा प्रसारयिष्यामि। अस्मिन् वर्षे अहम् उत्तमं कार्यं करिष्यामि। पितृवाय कार्यकर्तॄणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। अहं सर्वेषां प्रति उत्तमं व्यवहारं निर्वाहयिष्यामि। पितृवाय केन्द्राणि स्वच्छानि करिष्यामि। परमजी इत्यस्य आदेशम् अनुसृत्यं करिष्यामि। इदानीं यत् अस्मि तस्मात् अधिकं सुखी, समृद्धं, शान्तं, स्वस्थम्, आनन्दितं, शक्तिशालीं च कुरु। मम 2024 पितृवाय इत्यस्य शक्तिना श्रेष्ठं भवतु। आवश्यकतानुसारं रोगस्य सन्दर्भे संकटे मार्गदर्शनार्थं डॉक्टर अजितः मोबाइल +918160711859 संपर्कं करिष्यामि। पप्रवादसम् इच्छापूर्णता एव अहं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि, अथवा परमजी 1 लीटर् जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहम् 1 नूतन व्यक्तिं प्रति गुड्लक् पप्रकार्ड् अर्पयिष्यामि। पितृवाय कैलेंडरस्य विषये सूचनां दास्यामि। 1 ऑनलाइन पितृवाय कक्षायां भागं गृह्यात्। पितृवाय वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं पितृवाय अनुभवं वाट्सएप द्वारा 1-2 मिनिट
यावत् प्रेषयिष्यति। मम गृहे पृथ्वीवाय परम ज्ञान पत्रिका अंक 12 संकटनिवारण सह पृथ्वीवाय शक्ति अस्माकम् अहं गृहं प्राप्स्यामि इति वार्षिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।